స్టార్ట్. నమస్తే. నా పేరు ఆర్య. మా అమ్మ పేరు విద్య. మా నాన్న పేరు రామచంద్ర. మీ భగవద్గీత టీచర్ పేరు చెప్పు. మా టీచర్ పేరు రెగరి సరిత. సరిత మ్యామ్. రెగరి సరిత మ్యామ్. ఉమ్. ఏం చాప్టర్ చెప్తున్నా చెప్పు. 14th చాప్టర్. కళ్ళు మూసుకొని చెప్పేసి. ఓం శ్రీ పరమాత్మనే నమః. అథ చతుర్దశోऽధ్యాయः. గుణత్రయ విభాగ యోగः. గట్టిగా చెప్పమ్మా, వినపడట్లా. ఓం శ్రీ పరమాత్మనే నమః. అథ చతుర్దశోऽధ్యాయः. గుణత్రయ విభాగ యోగः. श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमां यज्ञात्वा मुनयः सर्वे परं सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय जयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिः च अहं बीजप्रदः सत्त्वं रजस्तम इति पुनः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकामनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि कृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनाम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य तु तामः प्रमादे सञ्जयति च। रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भारतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयाम्याति देहभृते ततोत्तमविदां लोकान् कमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वं सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसः भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वास्थाः मध्ये तिष्ठन्ति राजसाः जघन्या गुणवृत्तिष्ठाः अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानेतानतीत्यत्रीन्
देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तोऽमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः श्रीन्गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् श्रीगुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचार्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। థ్యాంక్ యూ. కరెక్షన్స్ చెప్పండి సరిత గారు. చాలా చోట్ల లేని చోట్ల దీర్ఘాలు పెట్టావు నాన్న, ఉన్న చోట దీర్ఘాలు తీసేసావు చాలా చోట్ల. అవన్నీ కొద్దిగా చూసుకోవాలి నాన్న. ఓకే. నాకు ఒక 3-4 గుర్తున్నవి, మిగిలినవి గుర్తులేవు కానీ. ప్రకాశ కమనామయం కామనామయం అని అన్నావు. కమనామయం ప్రళయేన వ్యథంతి చ కర్మణామశమస్పృహ. ఓకే. ఇంకా చాలా ఉన్నాయి నాన్న. ఓకే నాన్న. జయ దత్త.